गणेशपुराणं क्रीडाखण्ड पंचमोऽध्यायः अदित्यवरप्राप्तिः। ब्रह्मोवाच ममैव मानसपुत्रः कश्यपो बुद्धिमत्तरः पुण्यवान् धर्मशीलश्च तपस्वी विजितेन्द्रियः अतिकारुणिको लोके दुःखशोकावमर्दनः वर्तमानं भूतभावी जानाति मीलितेक्षणः मनसा सृष्टिसंहार कर्तवेदान्तपारगः सर्वशास्त्रार्थतत्त्वज्ञ समलोष्टाश्मकाञ्चनः अदितेर्यस्य ज्येष्ठासीत् पत्नीनां नातिवल्लभा सर्वलक्षणसम्पूर्णान् उपमा सा त्रिविष्टपे त्रिलोकीं भस्मसात् कर्तुं पातिव्रत्येन तेजसा शेषो यस्य गुणान् वक्तुं नेषो वक्त्रसहस्रकैः सेवन्ते यां सदा चाष्टन्नायिका गुणलब्धये शक्रादिसुरवृन्दानि जनयामास यानघा मूलप्रकृतिरूपा सा तादृग्रूपं समाश्रिता सा कदाचित् स्वकं कान्तं मुदिता ब्रवीत् स्वामिन् विज्ञप्तुमिच्छामि कृपां कृत्वा वदस्वतत् पतिं विना न चान्यास्ति गतिं सद्योषितां प्रभो। कश्यपोवाच सम्यक् उक्तं त्वया भद्रे मम प्रीतिकरे नघे तद्ब्रवीमि समापृच्छ यत्ते मनसि वर्तते। अदितिरुवाच इन्द्रादयो देवगणाः स्वस्य पुत्रत्वमागताः परमात्मा चिदानन्द ईश्वरो यः परात्परः यदा स्वपुत्रतामेष्ये तदा मे स्यात् स्थिरं मनः तस्य सेवां कर्तुमिहे उपायं तत्र मे वद येन स पुत्रतामेष्येत् कृतकृत्यं मनो भवेत्। मुनिरुवाच साधु प्रोक्तं महाभागे वचनं परितोषकम् यथा जलं तृषार्तस्य क्षुदितस्य च भोजनम् तथा मे वचनं जातं तव देवी सोतोषकृत् विना पुण्यं कथं पायात् विना पुण्यं कथं यायात् परमात्मा स्वपुत्रताम् तत्रोपायं वदेत्तं च हृदि कुरु स्थिरं प्रिये योगोचर श्रुतीनां च ब्रह्मादीनामगोचरः निर्गुणो निरहङ्कारो निरीहो निर्विकल्पकः यो माया विषयो मायान् अर्थको मायी मोहनः मायातीतोऽपि मायया आधार कारणातिगः माया विस्तारकारी च कार्यकारणकारणम् कथं साकारतां गच्छेत् अनुष्ठानं विना प्रिये। अदितिरुवाच कस्य ध्यानं कथं कार्यम् अनुष्ठानं मयाधुना केन मन्त्रेण वा कुर्वे तद्वदस्व महामुने। कवच एवं पृष्टो मुनिस्तस्यै नाम मन्त्रं समादिशत् पंचाक्षरं चतुर्थ्यन्तम् ओंकार पल्लवान्वितं
नमोऽन्तं ध्यानसहितं न्यासदैवतसंयुतं पुरश्चरणमार्गं च सर्वं तस्यै न्यवेदयत् ततः सा मुदिता ब्राह्मन् प्रणिपात पुरःसरम् कश्यपं निजभर्तारं पूजयामास सादरम् तदनुज्ञां समादाय जगाम तपसेवनम् स्नाता पवित्रवसना ध्यायन्ती स्थिरचेतसा विनायकं देवदेवं न्यासं कृत्वा यथाविधि स्थाने द्रुमलताकीर्णे निर्वाते निरुपद्रवे अदितिरुद्धकर्णा शुभासन परिग्रहा जजाप परमं मन्त्रं स्मरन्ति सा विनायकम् अनन्यवृत्तिमनसा साक्षात्कारम् अभीप्सति निराहारा वायुभक्ष्या जपध्यानपरा तस्यास्तपप्रभावेन निर्वैरा प्राणिनो भवन् धर्षिता देवता सर्वा किमियं साधयिष्यति एवं वर्षशतं तेपेदिति सा परमं तपः क्लेशान् बहुविधांस्तस्य दृष्ट्वा देवो विनायकः स्त्रीभावे च तथा धैर्यम् अभिरासीत् विनायकः तेजोराशि पुरस्तस्याः सूर्यकोटिसमप्रभः गजाननो दशभुजो कुण्डलाभ्यां विराजितः कामते सुन्दरतनुः सिद्धिबुद्धिसमायुतः मुक्तामालां च परशं बिभ्रद्यो मेघपुष्पजम् काञ्चनं कटिसूत्रं च तिलकं मृगनाभिजम् उरगं नाभिदेशे तु दिव्याम्बरविराजितम् महोराशिं पुरो दृष्ट्वा चकम्पे त्वदितिर्भृशम् निमील्य नयने मूर्च्छामियाय न्यपतद्भुवि जपं ध्यानं विसस्मार चिन्तयामास चेतसा किमागतं मम पुरो भाव्यं किमिदमद्भुतम् विस्मृताहं जपं ध्यानं किं वायं परमेश्वरः वरं दातुं समायातो महसा भासयन् दिशः एवं सा विह्वला यावत् तावद्देवो जगादताम् विनायक उवाच सोऽहं देवी दिवारात्रौ यं ध्यायसि च चेतसा दृष्ट्वा निष्ठां तपोघोरं वरं दातुम् उपस्थितः वरयस्व वरान्मत्तो यान् यान् कामयसे हृदया तां दास्यामि सन्तुष्टस्तपसानेन सुव्रते कवच तदीयवाक्यमाकर्ण्ये स्वस्था जातादितिस्तदा बद्धाञ्जलिपुटादीना प्रणनाम विनायकम् अवदच्च तदा देवम् अतर्क्यं मनसा सदा अदितिरुवाच त्वमेव सृजसे विश्वं प्रासीहंस्य किलेश्वरः नित्यो निरञ्जनो देवो निर्गुणो निरहङ्कृतिः नानारूपधरो नित्यो योगगम्योऽखिलार्थकृत् इदानीं सौम्यरूपेण वरं देहि विनायक यदि तुष्टोऽसि देवेश यदि देयो भरो मम तदा मे पुत्रतां याहि ततो मे कृतकृत्यता ततस्ते सेवनं यास्ये साधूनां पालनं भवेत्
दुष्टानां निधनं देव लोकानां कृतकृत्यत विनायक उवाच अहं ते पुत्रतां यास्य पास्ये साधुंश्च कण्टकान् हनिष्ये सकलां वाञ्छां पूरयिष्ये तवापि च क उवाच एवमुक्त्वान्तर्दधेसो देवदेवो विनायकः सदिति कश्यपं गत्वा सर्ववृत्तान्तमब्रवीत् अदितिरुवाच तवाज्ञया गतारण्यं तपस्तप्तं महत्तरं वरं दातुं महोरूप अगतो स गजाननः दृष्ट्वा स्वरूपं भीतास्मि ततो प्रार्थी विनायकः तेन नानाविधा दत्ता वरा मे मुनिसत्तम यास्ये पुत्रत्वमित्युक्त्वान्तर्दधेसो विनायकः सिद्धकार्या तव बलात् आगता स्वाश्रमं मुने क उवाच इति तस्य वच श्रुत्वा वरदानं सोधोपमम् जहर्षमुनिमुख्योऽसौ तया सह मुनीश्वर रेमा ते परय प्रीत्य मृतादिव निवृतो रेमा ते परय प्रीत्य अमृतादिव निवृतो इति श्रीमदादि श्रीमन्महागणेशपुराणे क्रीडाखण्डे 5मोऽध्यायः।